छन्दोज्ञानमिदं भवात् भगवतो लेभे सुराणां गुरुः। सर्वे अपि म्यूट् मध्ये अनुवक्तुं शक्नुवन्ति। तस्मात् दुश्चवनस्ततोऽसुरगुरुर्माण्डव्यनाम्ना ततः माण्डव्यादपि सैतवस्तत ऋषिर्यास्कस्ततः पिङ्गळः तस्येदं युषसा गुरोर्भुवि धृतं प्राप्यास्मदाद्यः क्रमात्। आदिमध्यावसानेषु यरता यान्ति लाघवम् भजसा गौरवं यान्ति मनौ तु गुरुलाघवम्। आदिमध्यावसानेषु यरता यान्ति लाघवम् भजसा गौरवं यान्ति मनौ तु गुरुलाघवम्। यमाताराजभानसलगम् स्यादिन्द्रवज्रा यदि तौ जगौगः उपेन्द्रवज्रा जतदास्ततो गौ उक्ता वसन्ततिलगात्तभजा जगौगः। पंचमं लघु सर्वत्र सप्तमं द्विचतुर्थयोः पुरुषष्ठं च पादानां चतुर्णां स्यादनुष्टुभिः। श्लोके षष्ठं गुरुज्ञेयं सर्वत्र लघु पंचमम् द्वितीयतुर्ययोर्ह्रस्वं सप्तमं गुरुचान्ययोः। इति कण्ठस्थश्लोकाः। पुनस्मरणार्थं प्रथमवर्गे अस्माभिः अक्षराणां गणना कृता। अनन्तरं गतसप्ताहे लघु गुरु निर्णयः कथं क्रियते इति अस्माभिः दृष्टं। पुनस्मरणार्थं ह्रस्वाक्षराणाम् अनन्तरं ह्रस्वस्वरयुक्तानि ये अक्षराणि सन्ति तेषां लघुः चिह्नं प्राप्यते। अनन्तरं दीर्घस्वराणाम् अनन्तरं दीर्घस्वरयुक्तानाम् अक्षराणां गुरुः चिह्नं प्राप्यते। परन्तु गुरु निर्णयस्य केचन विशेष नियमाः अपि सन्ति। यतः अनुस्वार अथवा विसर्गसहित अक्षराणां गुरुः इत्येव निर्णयं भवति। अनन्तरं यदा यदा वयं संयुक्ताक्षरं पश्यामः संयुक्ताक्षरात् पूर्वाक्षरं सदा गुरुः एव भवति। परन्तु संयुक्ताक्षरं तु गुरुः वा लघुः वा भवितुम् अर्हति। अनन्तरं पुनः अन्तिमनियमः पादस्य अन्ते ह्रस्वस्वरः भवति एव। तद् यदा कदा विकल्पेन अपि भवति। पादस्यान्ते यद्यपि लघु अक्षरं भवति चेदपि तस्य गुरुः एव वयं गुरुः इति एव निर्णयं कुर्मः। तावदेव विशेषनियमः। अनन्तरं यराता राजबानस अनन्तरं यरतन भजसम गणानां निरूपं कथं क्रियते। य गणस्य र अनन्तरं त अनन्तरं न पुनः भ ज स म इत्येतेषां गणानां निरूपणं कथं क्रियते इति किञ्चित् पश्यामः पुनः एकवारम्। अतः अहम् अत्र रिक्तः त्यक्तवान् अस्मि, रिक्तः स्थापितवान् अस्मि। वर्गे एव वयं तद् पूरयामः। एकः क्षणम्। अत्र प्रथमं लघुः गुरुः प्रथमं वयं स्थापयामः चिह्नम्। अनन्तरं कथं करणीयम् एतत्तु एतेषां कण्ठस्थं भवेत् एव।
या रा ताना भाजा साम या रा ताना इति एकस्मिन् टेबल मध्ये भवति भाजा साम अनन्तरम् अन्यस्मिन् टेबल मध्ये भवति तत्र उपरि वयं लघु स्थापयामः अनन्तरं डायगोनल् रूपेण लघु स्थापयामः तादृशम् आदिगुरुः आदिलघुः मध्यलघुः अवसानलघुः अन्त्यलघुः रिक्तस्थानानि वयं गुरुचिह्नात् वयं पूरयामः तावदेव अनन्तरम् अत्र सर्वत्र लघु न पुनः तावदेव गुरुः पुनः डायगोनल् स्वीकृत्य वयं गुरुः चिह्नं स्थापयामः रिक्तस्थानानि लघुः चिह्नात् पूरयामः अनन्तरं म गणस्य सर्वत्र गुरुः भवति एतदेव मम उपायः परन्तु तत्र श्लोकमपि एतेषां काव्यरुचिः अस्ति श्लोकस्यापि उपयोजनं भवितुम् अर्हति आदिमध्यावसानेषु यरता यान्ति लाघवम् भजसा गौरवं यान्ति मनौ तु गुरुलाघवम् इति श्लोकः यत्र य र त इति अक्षराणि दृश्यन्ते तत्र आदिलघुः मध्यलघुः अन्त्यलघुः भवति पुनः भज सम इत्यत्र आदिगुरुः मध्यगुरुः अन्त्यगुरुः भवति अनन्तरं मनौ तु गुरुलाघवं मगणस्य सर्वत्र गुरुः न गणस्य सर्वत्र लघुः अनन्तरम् एतदपि उपायः अस्ति यमाताराजभानसलगम् इति किञ्चित् प्रहेलिकारूपेण किञ्चित् दृश्यते तत्र प्रति अक्षरत्रयं स्वीकृत्य वयम् एतस्य उपायं वयं निरूपयामः अतः यत्र आदिलघुः एव भवति यगणः भवति पुनः अग्रिम त्रीणि चिह्नानि वयं स्वीकुर्मश्चेत् तत्र तादृशं भवति तत्र सर्वत्र गुरुः इत्यतः मगणः अनन्तरं पुनः तृतीय चिह्नात् वयं त्रीणि गणयामः तत्र किं भवति किं करोमि color change yeah एतस्य मगणः भवति पुनः तृतीय चिह्नात् वयं त्रीणि चिह्नानि गणयामश्चेत् तत्र अन्त्यलघुः भवति ततः तस्य तगणः भवति पुनः चतुर्थ चिह्नात् त्रीणि गणयामश्चेत् तत्र मध्य लघुः भवति तद् तु रगणः पुनः पंचम चिह्नात् त्रीणि गणयामश्चेत् मध्य गुरुः भवति तद् तु जगणः तत्र पश्यन्तु जगणः तत्र अस्ति
पुनः षष्टम चिह्नात् त्रीणि गणयामश्चेत् आदिगुरुः भवति, तद् तु भगणः। अनन्तरं सप्तम चिह्नात् त्रीणि गणयामश्चेत् सर्वत्र लघुः भवति, तद् तु नगणः। अनन्तरं वयम् एकमेव करणीयं, तत्र अष्टम चिह्नात् त्रीणि गणयामश्चेत् तत्र अन्त्यगुरुः भवति, तद् तु सकणः। तद् तु सकणः। एतदेव लघु गुरु निर्णयः। अनन्तरं गणस्यापि निर्णयः। तत्र वयं किं स्मरणीयम् इत्युक्ते प्रति अनन्तरं पश्यामः। एतद् तु पुनः एतस्मिन् वर्गे किञ्चित् नूतनविषयः, एतत्तु अस्माकं परीक्षायां प्रायः न दृश्यते एव, कोविदपुस्तके अपि नास्ति, परन्तु सौम्या भगिनी एतत् पाठयति। लघुरीत्या एव परिचयरूपेण एव सा अपि पाठयति। यतिः इति एकः विषयः छन्दसि एव वर्तते। तत्र यतिः इत्युक्ते विरामः इति वयं स्वीकुर्मः। अत्र ते वदन्ति, यथा वयं यमः इति वयं वदामः किल, प्राणायामः यमः इति। प्रायः तस्य मूलं तु कंट्रोल, प्रायः कंट्रोल समथिंग इति रूपेण वयं स्वीकुर्मः। एतद् यतिः किं करोति इत्युक्ते पद्यस्य यतिः करोति, पद्यस्य यमः करोति। कथम् इत्युक्ते तस्य उच्चारणसमये वयं कुत्र कुत्र स्थगयामः इति तत् निर्णयति। सामान्यतः वयं अस्माकम् अनुभवः एव भवेत् किल, सामान्यतः प्रतिपादस्य अन्ते वयं विरामं स्वीकुर्मः, श्वासं स्वीकुर्मः। परन्तु कदाचित् दीर्घपादे पादस्य मध्ये अपि यतिः भवति। तस्य किमपि चिह्नं नास्ति, परन्तु वयं कमा स्थापयामः, चिह्नम् इति नास्ति एव, केवलं तत्र श्लोकानाम् अथवा सूत्राणां दृश्यते कुत्र कुत्र यतिः भवेत् इति निर्णयः अस्ति एव, परन्तु तद् तस्य चिह्नं पृथक् रीत्या न कदापि न दृश्यते। कदाचित् तदेव मया उक्तं, साधारणतया पादस्यान्ते सर्वेषु वृत्तेषु अपि यतिः भवति, पास् भवति एव। अस्माकम् अनुभवः अपि तादृशं। कदाचित् दीर्घपादे पादमध्ये अपि भवति। उदाहरणं वयं पश्यामः, समस्तपदस्य मध्ये अपि भवितुम् अर्हति इति कथयन्ति। तस्यापि उदाहरणं वयं पश्यामः, परन्तु असमासस्य सुबन्तस्य मध्ये न। यथा वयं लक्ष्मणः इति वयं स्वीकुर्मः इत्युक्ते तत्र लक्ष्मणः इति तत्र पास् न भवति। तदपि वयं साधारणतया तादृशं वयं न कुर्मः। तत्र वयं पश्यामः, साधारणतया वयं पठामः, सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा इति। यथा वयं विना अवधानेन यथा वयं पठामश्चेत् अपि
यतिं स्वीकृत्य एव वयं पठामः नेचुरली इंट्यूटिवली तादृशमेव आगच्छति परन्तु यथा दीर्घ पद्यं यथा वयं पठामश्चेत् तत्र कश्चन नियमाः भवन्ति एव उदाहरणार्थं एतस्य वृत्तेः नाम प्रकृतिः इति भासते मया किञ्चित् अन्वेषणं कृतं प्रकृतिः इति वृत्तमस्ति तदपि वयं पश्यामः अस्मिन् वर्गे एव तत्र साधारणतया यतिः कुत्र भवेत् इति नियमः अस्ति प्रति वृत्तस्य नियमः यतिः कुत्र भवेत् इति अत्र प्रति सप्त सप्त अक्षरात् अनन्तरं यतिः भवेत् इति नियमः दोर्भिर्युक्ता चतुर्भिः स्फटिकमणिमयीम् अक्षमालां दधाना इति तत्र वयं पश्यामश्चेत् दोः दो इर्भि युक् युक्ता अनन्तरं च तु इर्भिः तत्र दर्शयामि क्षम्यताम् तत्र पञ्च षड् सप्त यथा वयं पश्यामश्चेत् तादृशं प्रति सप्त अक्षराणाम् अक्षरात् अनन्तरं यतिः दृश्यते एतत्तु प्रायः ते किं वदन्ति सूत्रे एव एतादृशस्य वृत्तेः यतिः कथं भवेत् इति द रूल इज इनबिल्ट in the description of the वृत्तं कदाचित् अतः तादृशं वयं न पठितुम् अर्हामः कथम् इत्युक्ते दोर्भिर्युक्ता चतुर्भिस्फटिकमणिमयीम् अक्षमालां दधाना हस्तेनैकेन पद्मं सितमपि च शुकं पुस्तकं चापरेण इति दोषाय भवति अतः एव अहं यद् उचितं यद् अनुचितम् इति तत्र मया लिखितं तत्र अनन्तरम् इतोपि एकम् उदाहरणं कुत्र पदमध्ये यतिः भवति एतस्मात् एतस्मिन् श्लोके अपि पादमध्ये यतिः तत्र पादस्य पदमध्ये यतिः एकस्मिन् समस्तपदस्य मध्ये अपि यतिः भवितुम् अर्हति सर्वे अपि जानन्ति एव वटविटपि समीपे भूमिभागे निषण्णं सकलमुनिजनानां ज्ञानदातारमारात् त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवं जननमरणदुःखच्छेददक्षं नमामि इति जननमरणदुःखच्छेददक्षम् इति एकमेव समस्तपदम् प्रायः भानुमहोदयेन एव अपि एतत् दत्तं समस्तपदस्य अध्ययनक्रमे एतत् गृहकार्ये एतत् पदं दत्तम् इति मम स्मृतिः जननमरणदुःखच्छेददक्षम् इति एकमेव पदं दत्त्वा तस्य विग्रहवाक्यं लिखतु इति तत्र जननमरणदुःखच्छेद दुःख तत्र यतिः भवेत्येव यद्यपि समस्तपदं भवति अनन्तरं पुनः अस्तु महोदय
यदि वृत्तस्य नियमे कुत्र यतिः भवेत् इति न निर्दिश्यते चेत् बै डिफाल्ट् सप्ताक्षरात् अनन्तरं भवति वा? न महोदय, आ, यदि न निर्णयति चेत् पादस्य अन्ते एव, प्रतिपादस्य अन्ते यतिः निश्चयेन सर्वेषु वृत्तेषु भवति। परन्तु केषुचन दीर्घवृत्तेषु यथा एकस्मिन् वृत्ते एकस्मिन् पादे एव 20 अक्षराणि सन्ति चेत् तत्र निश्चयेन नियमः भवति, कुत्र यतिः पादस्य मध्ये एव कुत्र यतिः भवति इति नियमः निश्चयेन भवति इति कथयन्ति। Default is at the end of every pada, परन्तु विशेषनियमः पादस्य मध्ये अपि भवति कदाचित्। यत् तादृशम् अस्ति चेत् तत् पूर्वमेव तत्र मेन्शन्ड् भवति। महोदय, actually every slokam is sort of constructed to give, the physiologic time needed for a breath. So, most of the slokas are constructed that way. I mean, not intentionally. Oh. महोदय, यत् भवती वदति किल तत् परमसत्यमेव। तत्र एकः रिसर्च् अपि करोति, प्रतिवृत्तस्य यतिः कुत्र भवति तद् अनुसृत्य अस्माकं प्राणस्य यमः कथं भवति, प्राणायामः एव भवति। यथा श्लोकस्य कथनं वयं कुर्मः, उदाहरणार्थं तस्य नाम अपि अहं वदामि। डॉक्टर संपदानंद मिश्रा इति एकः जनः अस्ति। तस्य संपदानंद मिश्रा इति अस्माकं परिचयः एकः जनः अस्ति। सः प्रायः दिल्ली मध्ये एव वसति। दिल्ली नगरे एव वसति। पुदुचेरी एवं वा? भवान् जानाति वा? आमामां महोदयस्य इतः पूर्वं चर्चा अपि वयं कृतवन्तः। अस्तु महोदय। न वदतु भवान् वदतु। न सः एतस्मिन् विषये प्रायः PhD कृतवान् अथवा नो चेत् अधुना कुर्वन् अस्ति। सः रिसर्च् कुर्वन् अस्ति। तस्य स्पेशालिटी छन्दः एव। प्रति छन्दसि प्रति वृत्ते कुत्र यतिः भवति तद् अनुसृत्य अस्माकं प्राणस्य यमः कथं भवति, तद् अनुसृत्य रोगाणां निवारणं कथं भवति इति सः करोति। आमां, तद् बहु परमवैज्ञानिकविषयः एतत् सर्वे अपि। It's there is physiologic sense behind all this. सत्यं। See, like by singing also they say you improve your lung function. आम्, सत्यम्। अत्र महोदयस्य एकं पुस्तकमपि अस्ति छन्दसः विषये, आङ्ग्लभाषया अस्ति, उत्तमम् अस्ति पुस्तकम्। सः अस्माकं गुरुकुले अपि सः एकवारं पाठितवान् आन्लैन्। बहु तस्य वर्गः हर्षयुक्तः भवति, आनन्देन आह्लादयति इति वदति किल, तत् तादृशमेव सः कारयति वर्गे अपि। ये बालकाः सम्यक् न वक्तुं न शक्नुवन्ति तेषां कृते प्रतिबालकस्य कृते भिन्नं भिन्नं श्लोकं ददति सः, दत्वा तेषां रोगनिवारणं करोति। उत्तमं पर्सनलैज्ड मेडिसिन् इव। तत् पुस्तकस्य नामम् अनन्तरं प्रेषयिष्यामि। धन्यवादः। अनन्तरं यूट्यूब् मध्ये अपि कृपया पश्यतु रुक्मिणी महोदय। नाम संपदानंद मिश्रा, डॉक्टर संपदानंद मिश्रा इति। अनन्तरं पुनः कश्चन पारिभाषिकविषयः। महोदय, एकः संशयः। अस्तु महोदय। पूर्व स्लाइड मध्ये
जनन मरण दुःख तत्र अष्ट अक्षराः न न क्षम्यताम्, एतत्तु भिन्नः वृत्तिः, एतत्तु भिन्नः। अस्तु अस्तु तत्र नियमः अहमपि न जानामि, नियमः कुत्र यतिः भवेत् इति श्लोके अथवा सूत्रे एव भवेत्। अस्तु धन्यवादः। अत्र पुनः कश्चन पारिभाषिकविषयः, छन्दानां जातिः अथवा वृत्तं। वृत्तम् इत्युक्ते अक्षरछन्दसः अन्यनाम। यथा वयम् उदाहरणार्थम् इन्द्रवज्रा, उपेन्द्रवज्रा, शालिनी, मालिनी, अनन्तरं शार्दूलविक्रीडितम् इति कश्चन नाम वर्तते। ते सर्वे अपि वृत्तानां नाम। वृत्तः पुनः वृत्तम् इत्युक्ते अक्षरछन्दस यदपि अस्माभिः पठितं एतावत् पर्यन्तं तदेव। अक्षरछन्दसः अन्यनाम वृत्तम् इति। जातिः इत्युक्ते वृत्तानां समूहः, a group or collection of vrittis. When I go forward, we can understand this even better. उदाहरणार्थं त्रिष्टुप्, गायत्री, अनुष्टुप्, बृहति, तादृशम्। एते वृत्तानां समूहः एषः। तस्य अन्यनाम छन्दस् इति वयं वदामः। पाठ्यक्रमस्य नाम एव छन्दस्, परन्तु तत्र the terminologies are different when we delve inside. So for somebody who is somebody who has no understanding of the meter concept in Sanskritam, we will say, I will teach you Chandas. Then when we delve inside, everything becomes slightly different. So Vrittam refers to a very specific type of Chandas called Akshara Chandas. Please remember, we have not talked about Matra Chandas. Then Jatihi ityukte वृत्तानां समूहः। पुनः उदाहरणार्थम् इन्द्रवज्रा, उपेन्द्रवज्रा इति वृत्तद्वयम् अस्ति किल, तौ द्वौ अपि त्रिष्टुप् इति जातेः अन्तर्गतं भवति। त्रिष्टुप् इति जातेः नाम, अतः छन्दसः नाम त्रिष्टुप्। त्रिष्टुप् इति छन्दसि अनेक वृत्तयः भवन्ति। तेषु उदाहरणम् इन्द्रवज्रा, उपेन्द्रवज्रा इति। तत्र कृपया पश्यन्तु, प्रतिपादे कति अक्षराणि सन्ति इति नियमा अनुसृत्य कति अक्षराणि भवन्ति इति अनुसृत्य जातेः नाम स्थाप्यते। अतः छन्दसः नाम स्थाप्यते। तत्र वयं पश्यामः, गायत्री इति छन्दसि षडाक्षराः भवन्ति प्रतिपादे, in every pada. So again पुनः पद्यस्य साधारणतया चत्वारः पादाः भवन्ति। प्रतिपादे कति अक्षराणि सन्ति इति अनुसृत्य छन्दसः नाम अथवा जातेः नाम वयं स्थापयामः। एकमेव अक्षरमस्ति चेत् उक्ता, अक्षरद्वयं वर्ततः चेत् अत्युक्ता, तादृशं। परन्तु साधारणतया वयं गायत्री, उष्णुक्, अनुष्टुप्, बृहति, पङ्क्ति, त्रिष्टुप्, जगति इति
प्रसिद्ध जाते जातीनां नाम ये सन्ध्यावन्दनं कुर्वन्ति ते अपि प्रायः जानन्ति सन्ध्यावन्दनसमये अपि वयम् एतत् सर्वे वयं वदामः गायत्री उष्णुक् अनुष्टुप् बृहति पङ्क्ति तृष्टुप् जगति इति अनन्तरं कृपया पश्यन्तु प्रति अक्षरे अधिकपक्षम् उत्कृतिः इति तावत् पर्यन्तं भवति परन्तु तस्मात् अधिकमपि भवितुम् अर्हति तस्यापि भिन्न भिन्न नाम वर्तते अपि भिन्न भिन्न नाम वर्तते एव साधारण यथा वयं पश्यामश्चेत् दण्डकम् इति अस्माभिः अधिकतया श्रुतं किल शारदा दण्डकम् अनन्तरं गरुडदण्डकम् इति वेदान्तदेशिकेन कृतं गरुडदण्डकम् इति अनन्तरं शारदादण्डकम् इति चन्द्रशेखर भारती स्वामिना कृतं तत्र एकस्मिन्नेव पादे शत अक्षरात् अपि अधिकं भवति परन्तु साधारणतया नियमः काव्ये प्रतिपादे कति अक्षराणि सन्ति इति अनुसृत्य छन्दसः नाम अथवा जातीनां नाम भवति तेषु गायत्री उष्णुक् अनुष्टुप् बृहति पङ्क्ति तृष्टुप् जगति इति प्रसिद्ध जातयः मम यत् दृष्ट्वा एव मम मनसि किञ्चित् एकः प्रश्नः स्फुरितः गायत्री मन्त्रे प्रतिपादे अष्टाक्षरात् अधिकं भवति अष्टाक्षरं भवति भर्गो देवस्य धीमहि अष्टाक्षरं भवति किल कथं तत्र ये अत्र लिखितमस्ति गायत्री छन्दसः अक्षरगणना 6 इति परन्तु गायत्री मन्त्रे अष्टाक्षराणि आगच्छति तत्र गायत्री मन्त्रस्य छन्दसः नाम निचृप् गायत्री इति वयं वदामः छन्दसः नाम एव निचृप् गायत्री इति अतः प्रथमपादे सप्ताक्षराणि अनन्तरम् अष्ट इति भवति यथा अहं एकं विद्वांसं पृष्टवान् तैः उक्तं वेदे छन्दसः भिन्नः काव्ये लेटर एवल्यूशन किल तत्र डिस्क्रिप्शन ऑफ छन्दस् इज डिफरेंट तत्र किंचित विषयाः भिन्नाः एव भवन्ति अतः तयोः भ्रमः मास्तु वयं केवलं काव्यस्य विषये एव वयं पठामः अतः तत्र गायत्री इति छन्दसि प्रतिपादे षडाक्षराणि एव भवन्ति अनुष्टुप् इति पश्यन्तु अनुष्टुभि अष्टाक्षराणि भवन्ति प्रतिपादे अतः भगवद्गीतायां वा कुत्रापि वयम् अनुष्टुप् अधिकतया वयम् अनुष्टुप् छन्दसः एव पठनं कुर्मः तत्र प्रतिपादे अष्टाक्षराणि वर्तन्ते महोदय सो गायत्री छन्दसि षष्ठाक्षराणि भवन्ति इति प्रतिपादे भवतः per line प्रतिपादे परन्तु काव्यविषये वा वेदविषये वा काव्ये एतत् सर्वे यद्यपि अस्माभिः पठितं काव्यविषये एव वयं पठामः अस्तु धन्यवादः तस्य कश्चन श्लोकः उक्तात्युक्ता तथा मध्या प्रतिष्ठान्या सुपूर्विका उक्ता अत्युक्ता मध्या
प्रतिष्ठा अन्या सुपूर्विका गायत्र्युष्णिक्कनुष्टुप् च बृहती पंक्तिरेव च तृष्टुप् च जगती चैव तथाति जगती मता शक्वरी साति पूर्वा स्यात् अष्टत्यष्टि ततः स्मृते धृतिश्चातिधृतिश्चैव कृतिः प्रकृतिराकृतिः विकृतिः संकृतिश्चैव संकृतिः तत्र मुद्रणदोषः संकृतिश्चैव तथाति कृतिरुक्कृतिः तत्र एतेषां नाम उक्ता अत्युक्ता मध्या प्रतिष्ठा सुप्रतिष्ठा गायत्री इति उत्कृति पर्यन्तम् उत्कृति इति जातौ उत्कृति इति जातौ अथवा उत्कृति इति छन्दसि प्रतिपादे षड्विंशतिः अक्षराणि वर्तन्ते. So that shloka is in which chandas? That it is in Anushtup. Anushtup. I think. There are so okay. Just to by heart, it will be easier if we know the chandas. Anantaram पुनः flowchart रूपेण मया कृतम् एतद् किञ्चित् प्रथमम् अक्षराणां संख्या वयं गणयामः तत् आधारीकृत्य जातेः निर्णयः कुर्मः यतः प्रतिपादे षडाक्षराणि सन्ति चेत् गायत्री जातिः प्रतिपादे 12 अक्षराणि सन्ति चेत् तत् कृपया पश्यन्तु अत्र प्रतिपादे 11 अक्षराणि सन्ति चेत् प्रतिपादे so one line is 11 so 4 lines will be 44 प्रतिपादे 11 अक्षराणि सन्ति चेत् तृष्टुप् इति जातेः नाम भवति पुनः लघुगुरु प्रकारं कुर्मः वयं तस्य विन्यासं कुर्मः अक्षरं लघुः वा गुरुः वा इति स्थापयित्वा गणविभाजनम् इत्युक्ते त्रीणि अक्षराणि स्वीकृत्य लघु गुरु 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 लघु गुरु इति त्रीणि तदेव गणविभाजनम् इति मया लिखितं तत्र so we will mark every 3 पुनः तस्य निर्णयं कुर्मः पुनः मुद्रणदोषः क्षम्यतां निर्णयः वयं कुर्मः तद् यगणः वा तगणः वा भगणः वा इति प्रथमं जातेः निर्णयः अनन्तरं लघुगुरु निर्णयः गणविभाजनं गणनिर्णयः अनन्तरं वृत्तस्य निर्णयः कदाचित् यत् वयं न पठामः यतिः अपि भवति कदाचित् यतेः अनुसृत्यापि विशेषवृत्तयः भवितुम् अर्हन्ति परन्तु तस्मिन् विषये वयं न पठामः अहमपि तद् न जानामि पुनः अद्य वयं कश्चन उदाहरणार्थं वयं वृत्तत्रयं स्वीकुर्मः तस्य किञ्चित् विस्तृतरूपेण वयं पठामः प्रथमम् इन्द्रवज्रा इति साधारणतया तद् कोविदपुस्तके अपि एतदेव प्रथमम् अस्ति इति अहं मन्ये इन्द्रवज्रा इति तस्य सूत्रं स्यादिन्द्रवज्रा यदि तौ जगौ गः इति अर्थात् इन्द्रवज्रा स्यात् इन्द्रवज्रा यदि तौ जगौ गः इत्युक्ते त ज तगणः जगणः अनन्तरं पृथक् रूपेण गुरु अक्षरद्वयं तत्र
भवन्ति अन्ते प्रतिपादे प्रथमं तगणः अनन्तरं तगणः अनन्तरं जगणः अनन्तरं गुरु अक्षरं तद् तत्र शेषः भवति उदाहरणार्थं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये इति प्रसिद्धः श्लोकः तत्र वयं पश्यामः केनापि तत्र साहाय्यं क्रियते वा प्रथमम् अक्षरगणना वयं कुर्मः अनन्तरं लघुगुरु चिह्नं कुर्मः अहं करोमि अस्तु हर्षा महोदय कृपया क्रियतां प्रथमम् ओके अक्षरस्य विभागं कुर्मः ओके लो का भी रा मम रा अणा र अंग धीरम सो एक अनन्तरं लघु गुरु चिह्नं स्थापयामः 11 एकादश गुरु एकादश अक्षराणि सत्यम् आम् अक्षरस्य गणना सत्यम् गुरु लो गुरु क्षम्यताम् एतद् दृष्ट्वा एव वयं वक्तुं शक्नुमः एतस्य जातिः तृष्टुप् इति we don't have to memorize the table. It is very difficult to memorize that table, but one shortcut that I found out is if we remember Gayatri, Ushnik, Anushtup, Brihati, Pankti, Trushtup, Jagati, we should be good with most vrittas. Anantaram kripaya uchchita lo iti लो is guru, ka is guru, guruhu bhi laghu, laguhu ra is guru, ekah akshanam am ra ra guru ma anusar asti chet guru ra laghu ana laghu ra I think guru ang asti chet guru because it is preceding a samyukta akshara anga is laghu. This is it. The samyukta aksharam itself is laghu. Anantaram dhi is guru. Guru. तत्र प्रथमं तादृशं वयं कुर्मः अनन्तरं वयं किं कुर्मः गण एकः क्षणं कलर् चेञ्ज् करोमि वा इति पश्यामि पुनः तत्र प्रति त्रीणि चिह्नानि स्वीकृत्य तेषां विभजनं कुर्मः तादृशम् Okay, so prathama tagana guru laghu tagana. So if you look at the table again, so what you can do in the exam is tatra vayam kone eva tadrisham ya ra ta na iti स्थापयित्वा अनन्तरं भा जा sama तत्र स्थापयित्वा गुरुः लघुः गुरुः लघुः गुरुः तादृशं वयं कुर्मश्चेत् तत् सुलभतया आगच्छति तादृशं वयं कर्तुम् अर्हामः परीक्षायाम् ओके पुनः तगणः एव ओके लघु गुरु लघु मध्य गुरुः ज गणः ज गण भ ज सम and गुरु
and then guru guru. So you see the shloka there, you see the sutram ta ta tau jagau gaha. So tau two tas, ja one jaganaha, anantaram gau gau gaha. Tatra ityukte गुरु अक्षराणि तत्र द्वयं भवति अन्ते पादस्य अन्ते। महोदय, एकः सन्देहः। तत्र लोकाभिरामं इति पदस्य परे विरामः भवति। सत्यं, परन्तु तदेव मया पूर्वम् उक्तं यतेः विषये अपि अधिकतया मम ज्ञानं नास्ति, परन्तु सौम्या भगिनी अपि तत् न पाठयति, पुस्तके अपि तत् नास्ति। साधारणतया यतिः पादस्य अन्ते एव भवति, यदा कदा पादस्य मध्ये अपि भवति। लोकाभिरामं तादृशं वयं वदामः किल, पादस्य मध्ये अपि भवति, परन्तु तद् अनुसृत्य वृत्तेः नाम परिवर्तयति वा न वा इति अहं न जानामि। परन्तु ते वदन्ति तद् अनुसृत्यापि वृत्तेः नाम परिवर्तयितुं भवति इति। अतः you can have the same number of letters, you can have the same लघु गुरु निर्णयः, परन्तु just based on the yati, the name of the vritti can change. Astu, because you can't say Ramam Ranarangadiram without Virama. Satyam. यतः तादृशमेव राजीवनेत्रं रघुवंशनाथं तादृशं प्रायः अन्येन क्रियते वा? राजीवनेत्रं रघुवंशनाथम् इति। अहं वदामि महोदय? अस्तु महोदय, तत्र वयं स्वीकुर्मः तद् राजीवनेत्रं रघुवंशनाथम् इति एकादशाक्षराणि एव भवन्ति। अतः कृपया लघु कुरु चिह्नमेव पुनः एकवारं स्थाप्यताम्। रा इति गुरु, जी गुरु, व लघु, ने गुरु, त्रम गुरु, र लघु, घु लघु, वम न वा बट परे अंश इति भवति, तत्कारणेन गुरु। तत्र वयं तादृशं न वदामः किल, अम् अह इत्यत्र वयं तत्र नियमः। Okay, then लघु श, लघु श is लघु, and then ना गुरु, थम गुरु। उत्तमं। पुनः गणविभाजनं क्रियताम्। गणस्य निर्णयः अहमेव करोमि, गणविभाजनं। गणस्य निर्णयं कृपया दीयताम्। So लघु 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 गुरुः गुरुः लघु। गुरु गुरु लघु तत्र भवति तगण, तगण, and then again guru guru laghu tagana, and then laghu guru laghu jagana, अनन्तरं गुरुः गुरु। गुरु तदेव स्यादिन्द्रवज्रा यदि तौ जगौ गः। अतः सूत्रे एव, वृत्तस्य सूत्रे एव अन्तर्गतम् अस्ति लक्षणं। तस्य लक्षणं गुरुचिह्न गुरुः लघुः विभाजनं कथं भवति इति सूत्रे एव अन्तर्गतम् अस्ति लक्षणम्। एतेषां सूत्राणि पाणिनेः सूत्रपाठेन अस्ति। न पिङ्गळाचार्यस्य सूत्र, पिङ्गळाचार्यैः कृतम् एतत्। ओके, अस्तु, पुनः अग्रे सरामः किञ्चित्।
एतत् अहं किं करोमि, अन्ते समयः अस्ति चेत् अहं दास्यामि, नो चेत् किञ्चित् अग्रे सरामः। अहं गृहकार्यरूपेण अपि अहम् एतत् प्रेषयामि। आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं, काञ्चनाद्रि इति मुद्रणदोषमस्ति तत्र, काञ्चनाद्रि पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनम् इति। कृपया तत् अहं पुनः परिष्कृत्य अहं प्रेषयिष्यामि। अनन्तरं महोदय अग्रिम एकमपि प्रश्नः आम्। द रघु रामस्य स्तोत्रे भवान् सिङ्ग् साङ्ग् मोड् तदपि इन्क्लूडेड् इन् द थिङ्ग् आर् दट् इस् न तद् ममापि प्रश्नः, तद् कश्चन रागः भवति वा इति, परन्तु तादृशं न। रागं तु वयं भिन्नं भिन्नं स्थापयितुं शक्नुमः, परन्तु छन्दस्तु एकमेव भवति, छन्दः तु एकमेव भवति। रागं तु वयं भिन्नं भिन्नं स्थापयित्वा वयं गातुं शक्नुमः। अनन्तरं उपेन्द्रवज्रा उपेन्द्रवज्रा जतजास्ततो गौ इति, तत्र जतजास्ततो गौ, जतज ततः गौ, गुरुः गुरुः। तत्र वयं पश्यामः, त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देव देव इति प्रसिद्धः श्लोकः कश्चन। तत्र वयं पश्यामः, केनापि क्रियते वा? अहमेव अक्षरगणना झटिति वदामि। त्व मे ब मा ता च पी ता त्व मे व, एकादशाक्षराणि वर्तन्ते। प्रत्यस्मिन् पादे एकादशाक्षराणि वर्तन्ते। कृपया गणना क्रियतां, निश्चयेन एकादशाक्षराणि एव भवन्ति। कृपया केनापि लघु गुरुचिह्नं लघु गुरु निर्णयं कृपया क्रियताम्। राजश्री महोदय करोति वा? रोहिणी महोदय? अस्तु महोदय, अनन्तरं अहं करोमि। अस्तु। त्व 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 लघु, लघुः, मे गुरु, गुरुः, व लघु, लघुः, मा गुरु, गुरुः, ता गुरु, च लघु, पि लघु, ता गुरु, त्व लघु, मे गुरु, व लघु. So here is where the problem is. So please pay attention here. कृपया अवधानेन श्रूयताम्। तत्र व पादस्य अन्ते इति भवति इति कारणात् गुरुः भवति। यद्यपि लघुः एव, ब इति यद्यपि लघुः, परन्तु पादस्य अन्ते भवति इति कारणात् गुरुः। तत्र वयं तादृशं न भवति, तद् वा लघुः एव भवति। भवान् उक्तवान् किल, एतत्तु विकल्पेन एव भवति। तत्र सूत्रे अस्ति, ज त ज अनन्तरं गुरुः द्वयं भवति एव इति सूत्रे एव अस्ति। अतः निश्चयेन अन्तिम व इति अक्षरं गुरुः एव, लघुः न। So this is what I meant by saying that it will be specified in the sutram as to what the lakshana is, and therefore based on that padasya ante yadyapi laguhu aksharam bhavati tat guruhu eva चिह्नं स्वीक्रियते तेन। अस्तु पुनः गणस्य विभाजनं कुर्मः। त्रीणि त्रीणि अक्षराणि स्वीकृत्य तस्य विभाजनं कुर्मः। अनन्तरं कृपया
गणस्य नाम उच्यतां महोदय। जगण जगण जगणः यरतन तगण तगणः जगण गुरुः गुरुः तावदेव अग्रिम पंक्तेः अपि तादृशमेव भवति। तत्र जगणः प्रथमं, पुनः तगणः, अनन्तरं जगणः, अनन्तरं गुरुः गुरुः। तदेव जतजास्ततो गौ इति सूत्रे अस्ति, अन्तर्लीनमस्ति। मया क्रियते तत्र एकवारम् अहमपि प्रयत्नं कृतवान् वर्गात् पूर्वं। तावदेव प्रत्यस्मिन् पादे तादृशम् एव अस्ति। तत्र वयं मिलित्वा एतत्तु नूतनः विषयः, वयं सर्वे मिलित्वा कुर्मः। सर्वे अपि एतत् पठितवन्तः, भानुमहोदयः पठितवान् किल। एकातपत्रं जगदः प्रभुत्वं नवं वयः कान्तमिदं वपुश्च अल्पस्य हेतोर्बहुहातुमिच्छन् विचारमूढः प्रतिभासि मे त्वम् इति रघुवंशस्य द्वितीयसर्गस्य प्रायः चतुर्विंशतितमश्लोकः इति मन्ये। महोदयेन पाठितमेव। तत्र वयं किञ्चित् पश्यामः। एकातपत्रं जगतः प्रभुत्वम्, अतः एकादशाक्षराणि वर्तन्ते प्रथमपादे। अधुना केनापि लघुचिह्नं लघुगुरुः निर्णयः कर्तुं कोऽपि अर्हति वा? सुधा महोदय कृपया क्रियताम्। एकातपत्रं जगतः प्रभुत्वम् इति। ए गुरुः, का गुरुः, त लघुः, प लघुः, त्रम one second. पा लघुः वा निश्चयेन? पा लघुः Oh, एव, no, परन्तु no. संयुक्ताक्षरात् पूर्वम् इति कारणात् आम् गुरुः, गुरुः, त्रम गुरुः, गुरु, ज लघुः, ग लघुः, तः गुरुः, and प्र लघुः, प्रा इति संयुक्ताक्षरं परन्तु लघुः, लघुः, भू गुरुः, हू इस् गुरुः, त्वं गुरुः। कृपया एतस्य किं गणस्य निर्णयं कुर्मः वयं। तगणं, तगणः, तगणः, again तगणः, and this is जगणः, जगणः. So, and then you have two gurus, right? Guru. So this is the lakshana of which vrittam now? Adhuna eva asmabhihi patitam. tat पुनः ता अनन्तरं जगणः अनन्तरं केवलम् अक्षरद्वयं गुरु अक्षरद्वयम् अस्माभिः पठितं किल अधुना इतः पूर्वं। आम् महोदय, आम् महोदय। इन्द्रवज्र उपेन्द्रवज्र पठितं किल, तयोः कः? इन्द्रवज्र स्यादिन्द्रवज्र यदि तौ जगौ गः इति। इन्द्रवज्र, इन्द्रवज्र, इन्द्रवज्र। प्रथमम् एकादशाक्षराणि सन्ति इति कारणात् त्रिष्टुप्, त्रिष्टुप्, त्रिष्टुप्,
श्वोणकं त्रिष्टुप् अनन्तरं त्रिष्टुप् छन्दसि इन्द्रवज्र त्रिष्टुप् छन्दसि इन्द्रवज्र पुनः केनापि अन्यैः क्रियते वा अग्रिमपादः अग्रिमपादं नवं वयः कान्तमिदं वपुश्च पुनः न वं वायः कान् का इंत मी दम वपुः वपु इश्च अतः पुनः एकादशाक्षराणि एव रोहिणी महोदय वदति वा आम् आम् न न वं वयः न लघु वं कुरु लघुः व वं गुरुः कुरु गुरुः व लघुः लघुः यः कुरुः आ का कुरुः गुरुः गुरुः इंत लघुः इंत लघुः नि इंत इंत is लघु लघुः आम् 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 मी लघु लघुः लघुः दम कुरुः बा लघुः पु गुरुः गुरुः च लघु नो इष्ट इस् लघु सारी इश्च इस् लघुः क्षम्यताम् पदान्ते भवति पदान्ते भवति इति कारणात् तद् गुरुः एव तदेव एक रेस् कथं करणीयम् रेस् तद् लघुः न गुरुः एव किमर्थम् इत्युक्ते पादान्ते अस्ति तत्र पुनः वयं कुर्मः गणस्य विभाजनम् जगणः एकः क्षणः जगणः तगणः तगणः again जगणः and then गुरुः गुरुः तस्य भिन्नः वृत्तम् इति भाषते किल भिन्नं परन्तु जातिः तु एकमेव त्रिष्टुप् एव परन्तु एतस्य लक्षणम् उपेन्द्रवज्रस्य लक्षणम् अतः प्रथमपङ्क्तिः इन्द्रवज्र द्वितीयपङ्क्तिः उपेन्द्रवज्र इति अस्तु इति भवति चेत् तस्य नाम एव अन्यनाम भवति उपजातिः इति उपजातिः इति भिन्नं वृत्तम् इतोपि अन्यस्य वृत्तस्य नाम तत्र प्रथमपादम् उपेन्द्रवज्र द्वितीयपादस्य इन्द्रवज्र अथवा पर्याय अपि प्रथमपादस्य इन्द्रवज्र द्वितीयपादस्य उपेन्द्रवज्र अनन्तरं तृतीयचतुर्थपादयोरपि तादृशमेव एकस्य उपेन्द्रवज्र एकस्य इन्द्रवज्र इति आल्टर्नेटिंग भवति तत् तस्यापि लक्षणमस्ति only these two for upajatihi it is only these two they have to alternate okay anantaro dirita lakshma bhajau padau yadiya upajatayastaah iti ityukte tatra prathama pankteः उपेन्द्रवज्र द्वितीय पंक्तेः इन्द्रवज्र इति साधारणतया भवति नो चेत् परिवर्त्यापि करारविन्देन पदारविन्दं
पुनः प्रसिद्धश्लोकमेव मुखारविन्दे विनिवेशयन्तं वटस्य पत्रस्य पुटेशयानं बालं मुकुन्दं मनसा स्मरामि इति बालमुकुन्दाष्टकम्। तत्रापि तावदेव भवति रघुवंशस्य यथा अस्माभिः दृष्टं तावदेव तत्रापि प्रतिपादे उपेन्द्रवज्रा वा इन्द्रवज्रा वा परिवर्त्य भवति। प्रथमं उपेन्द्रवज्रा अनन्तरम् इन्द्रवज्रा, नो चेत् प्रथमम् इन्द्रवज्रा अनन्तरम् उपेन्द्रवज्रा इति आगच्छति। महोदय अहं मन्ये गीता श्लोकानां मध्ये अपि यत्र एकादश अक्षरा भवति तत्र उपजाति प्रायः त्रिष्टुप् छन्दस् आम् उपजाति इति वक्ष्यते मम ऊर्ध्वमूलमधः शाखम् अश्वत्थां तत् अस्ति किल तत् तत्र अनुष्टुप् अष्टुप् वा एवं वा भूषुलि अनुष्टुप् यत्र यत्र त्रिष्टुप् आगच्छति तत्र एव वृत्तेः नाम आम् उपजाति इति वक्ष्यते मम गुरु भवितुम् अर्हति। अनन्तरं तत्रापि वयं पश्यामश्चेत् तादृशमेव भवति। अनन्तरम् इतोपि एकं वृत्तं पश्यामः। अनन्तरं समयः अस्ति चेत् वयं पुनः पूर्वं गत्वा प्रयत्नं कुर्मः। वसन्ततिलका इति एकं वृत्तं। ये ते त्रयः अपि, अतः वसन्ततिलका, इन्द्रवज्रा, उपेन्द्रवज्रा उपजातिः, अतः वृत्तचतुष्टयम् एव कोविदपुस्तके अस्ति। अनन्तरम् अनुष्टुप् अपि, परन्तु प्रथमम् एतत् पश्यामः, अनन्तरम् अनुष्टुप् विषये वयं पश्यामः। उक्ता वसन्ततिलका तभजा जगौगः गङ्गातरङ्गरमणीयजटाकलापम् गौरी निरन्तरविभूषितवामभागम् प्रियमनङ्गमदापहारम् वाराणसीपुरपतिं भज विश्वनाथम् इति विश्वनाथाष्टकम्। तत्र वयं अक्षरस्य गणना कुर्मः झटिति। ग इंगा त र इंग र म नि य ज टा क ला पम्। चतुर्दशाक्षराणि दृश्यन्ते वा महोदय? तत्र सो तत्र एकः क्षणम्। So in every line there are 14 aksharas, right? So it falls under shakvari, not shakkari, shakvari. Shakvari iti jatehe nama, chandasaha nama shakvari iti. So the name of the chandas or the jatihi is shakvari. But we are going to decide but we know that the vrittam is Vasanta Tilaka. Okay. So तस्य लक्षणं वयं पश्यामः। केनापि क्रियते वा पुनः लघुः गुरुः प्रकरणं महोदयेन अथवा प्रशान्तमहोदयः अपि आगतः इति मन्ये।
परन्तु हर्षा महोदय प्रथमं भवत्याः एव आरम्भं क्रियते कृपया भवती वा नो चेत् प्रशान्त महोदयः वा क्रियताम् If Prashant Mahodaya wants to do, otherwise I will do. Okay, I will do it. Yeah, prayatnam karoti. Go, then re. नो गा इस् लघुः वा गुरुः वा इति कृपया उच्यताम् Okay, sorry. Ga, laghu, लघु लघुः वा laghu. तत्र पश्यतु इङ्गा इति अस्ति Angat, किल atra, guru, गुरु angat, गा ta, laghu, इङ्गा दिस् इस् आल्सो गुरुः त ta, यु सेड् इस् लघुः laghu, पुनः रा ra is laghu, रा इस् रघु परन्तु अनन्तरं पुनः इङ्ग इति अस्ति अतः गुरुः भवति inga, guru, तत्र इङ्ग इट्सेल्फ् इस् लघुः इङ्ग इस् ओन्ली दट् संयुक्ताक्षर दट् इट्सेल्फ् केन् बि गुरुः और लघुः न अतः ह्रस्वस्वरः इति कारणात् तद् लघुः एव रा ra, laghu, लघुः ma, laghu, लघुः ni, guru, गुरुः ya, laghu, ja, laghu, ta, guru, ka, laghu, la, guru, guru. गुरु सो अत्र पश्यामश्चेत् वयं पुनः किं कुर्मः गणस्य विभाजनं कुर्मः त्रीणि त्रीणि स्वीकृत्य एकः क्षणम् कृपया गणस्य नाम अपि वदति वा महोदय प्रथमम् अन्त्यलघुः I don't have the table in front of me. I'm sorry. That is okay. I will help you make the table. Ya, ra, ta, na. So laguhu is in the first letter is laguhu, middle letter is laguhu, First, second, last third, letter yeah, is third. laguhu. All letters are laguhu. Then bha, ba, ja, sa, ma. First letter is guruhu, middle letter is guruhu, last letter is guruhu. All letters are guruhu. Okay, so the first one is the तो अन्त्य लघुः इत्युक्ते laghu. which gana it is Laghu, then jag. so here it is antya laguhu, right? So guruhu laguhu, the pattern is this of Guru, tagana, guru. right? Takara, tagana. tagana पुनः गुरुः लघुः लुगुः कुत्र दृश्यते Guru, laghu, laghu. Guru, yagana. no गुरुः लघुः लघुः Laghu. this is ba Bha, गुरुः sorry. लघुः लघुः so bagana Then the next is jagana. जगणः Then the next again it's jagana. जगण so then that is the lakshana tabhajaja tabhaja jagaugaha vasantatilaka The last one is yagana. Then guru, no. Laghu, guru, guru.
Which one? The last one. No. You're saying Varanasi Purapatim there? No, it's okay. No. No, last two aksarani. No, Antimam to Guru Guru. Parantu that is already in the sutra, no? Jagau Gaha iti. So the last two Ah. are Guru Aksharas. They are left alone. Aksharas. They won't count into a Gana. So you will have Ganas and then you'll have freestanding Aksharas also. And those freestanding Aksharani will also be counted into one of the Gana, into the name of the Vritti. Because you cannot have, see, for every pada, the number of Aksharas can be 1 to any number, right? But the Ganas are only in multiples of 3. So you're always going to have something left over unless the jati number itself is a multiple of 3. You're always going to have 1 or 2 left over. No? So that will be built into the sutram itself, what those letters should be. महोदय तत्र सूत्रे गः इति अन्ते अस्ति कः अर्थः इत्युक्ते गः इति गुरु अक्षरद्वयं वर्तते That- गणस्य द्वित्वं नास्ति फ्री स्टैंडिंग गुरु अक्षरयोः द्वित्वं. So it is 2 free standing guru aksharas, not 2 guru ganas. अस्तु गौ इति द्वे गुरु अक्षराणि So gau can technically also mean 2 अस्तु so okay अस्तु. but there are no ga ganas. But no परन्तु त्रीणि गुरु इत्युक्ते मगण अस्ति, right? correct. So to say that it is not Magana, Parantu, it's freestanding. Correct, probably. अस्तु किञ्चित् वयम् अत्र एव विरमामः. अनुष्टुप् इति विषये किञ्चित् अधिकं पठनीयमस्ति. इतोपि एषः प्रसिद्धः श्लोकः भवद्भिः प्रायः ज्ञायते एव. योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम् इति ध्रुवस्तुतेः श्रीमद्भागवतपुराणस्य ध्रुवस्तुतेः दृश्यते. ध्रुवः भगवन्तं दृष्ट्वा झटिति अयं श्लोकं वदति. योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्ताम् इति. तद् श्लोकं वसन्ततिलका इति वृत्ते अस्ति. अत्र इतोपि विषयः प्रायः किञ्चित् रुचिकरविषयः एव. वसन्ततिलका, इन्द्रवज्रा, उपेन्द्रवज्रा इत्येते नाम्नि अपि कश्चन महत्त्वं वर्तते इति वदन्ति, परन्तु अहं न जानामि. उदाहरणार्थं सम्पदानन्दमिश्रा महोदयः वदति शार्दूलविक्रीडितम् इति वृत्तम् अस्ति इति मया उक्तं किल. तत्र किं वदन्ति इत्युक्ते यथा शार्दूलः व्याघ्रः तस्य मृगं दृष्ट्वा प्रथमं सम्यक् उपविशति, अनन्तरं दीर्घं लङ्घनं करोति किल. तादृशं प्रथमं वयं यथा तत्र पादे यतिः भवति, बहुकालात् अनन्तरं यतिः भवति. आफ्टर् 12 letters, then after 7 letters. इत्युक्ते प्रथमलङ्घनं तु दीर्घं भवति, अनन्तरं लघु लघु लङ्घनानि भवन्ति. यदा शार्दूलः धावति तस्मिन् समये प्रथमलङ्घनं तु दीर्घं भवति, अनन्तरं लघुः लघुः भवति किल. तादृशं शार्दूलविक्रीडितम् इति वृत्ते
एकोनविंशतिः अक्षराणि वर्तन्ते प्रतिपादे यतिः 12-7 इति पैटर्न तत्र आगच्छति. So you cannot do 10-7 or as you wish. It is 12 and 7. So you cannot do 10 and 9. You cannot do 8 and 11 like that. So it will be in a very specific way 12 plus 7, 12 plus 7, 12 plus 7. शार्दूल विक्रीडितम् इति. तादृशं सः किं वदति सम्पदानन्दमिश्रमहोदयः, वृत्तस्य नाम्नि अपि कश्चन महत्त्वं वर्तते इति. तस्मिन् विषये ममापि ज्ञानं नास्ति, तावदेव. अत्र स्थगयामः वा? अहं गृहकार्यरूपेण प्रेषयामि वा अथवा अधुना एव भवन्तः प्रयत्नं कुर्वन्ति वा? महोदय, एकः प्रश्नः अस्ति मम कृते. God, I forgot what it is. न स्मरामि महोदय. पुनः झटिति स्फुरति एव. एकं मया कृते एकं प्रश्नमस्ति. अस्तु. प्रथमं स्लैड् छन्दो. अत्र यदि वयं लघु गुरु करणीयं तत्र third line rushi, right? So ru is laghu, किन्तु श परे आगच्छति चेत् गुरु करणीयम्. न, ऋ is a swaraksharā, na? It is a laghu swaraksharam, so it is a laghu aksharam eva. Shihi, but this is a guru aksharam. But किमर्थं? किमर्थम् इत्युक्ते ऋषिर्यास्कः इर्या इति अत्र अस्ति इति कारणात्. ओके. किन्तु श स्वयं संयुक्ताक्षर अस्ति, राइट? Sha is a standalone aksharam, no? That is not. So sa, sha, sa, ha, sha, sa, sha, sha, sa, sha, sa, sar iti agacchati kila. Yara, lava, sha, sha, sa, ha. Sharada sha prathamam, anantaram shanmukaha, anantaram saraswati iti sakaraha, anantaram ha. So it is a standalone aksharam. This is not a samyukta aksharam. And another question, shra. Shra iti, it is a samyukta aksharam of ish plus ir plus akara. Shra. Shrihi iti. Right. So tasmat purve any aksharani laghu asti chet guru bhavati. It will be guru. Nischayana. Dhanyavad. Mahodaya, so Mandavyadapi, that's a Kankana dosha. Is this Mandavyadapi? Kutra Mahodaya? Satyam, Mandav, Satyam. Mama prashnaha, Chandas iti Pratipadikam, so Shashti Bhuvachane. Chandasam, right? No, there somewhere you wrote Chandanam, so I just then got confused. Oh. महोदय, लोकाभिरामम् इत्यस्मिन् श्लोके चतुर्थपादे प्रपद्ये इत्यस्ति अन्तिमं पदम्. अन्तिमं पदं प्रपद्ये.
लघु लघु गुरु अस्ति किल तत्र एकः अक्षरः दीर्घं दीर्घम् अनन्तरं सारी लघुः गुरुः लघुः अनन्तरं गुरुः पुनः गुरुः पुनः लघुः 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 गुरुः गुरुः लघुः हम्म। न न न अत्र लघुः अनन्तरं गुरुः गुरुः कथं प तत्र गुरुः इद्ये इति संयुक्ताक्षरमस्ति किल ओ अस्तु तत् तादृशम् आगच्छति किल तत् No, अहं लिखितुं न आगतम् एकारः अस्ति No, अपि. it actually should be written like this. I was not able to type it like this. न No, मम no, but एकारः अस्ति, that itself, that will no make it. that's not the question, Mahodaya. Don't worry about it. I got the answer. धन्यवादः. अस्तु अस्तु तर्हि विरमामः अत्र. महोदय एकः प्रश्नः. अस्तु. सुभाषितं प्रथमः सुभाषिते सेकेंड लाइन परं परोपकारार्थं यो जीवति स जीवति, तत्र यो जीवति सः जीवति इति भवति वा? No, we cannot take it like that. Only स वा? We have to take it as sa only. We cannot do all the sandhi karyams and do it. We have to take the shlokam as it is and do the Laghu Guru Niranaya. So saha will be taken as only sa. It So, says yo jivati sa jivati. this is why these kavis will play around. So sometimes you will see they would have mentioned saha itself. Sometimes they will just put sa. They will do this mainly to fit to the chandas. So Ramo vanam gacchati. प्रायः रामः वनं गच्छति अपि, परन्तु this जीवति स जीवति सः जीवति, that स जीवति it is. So तत्र स इत्येव स्वीकरणीयम्. Oh, अस्तु. It will change the entire vrittam if you do saha. We cannot split into sandhis and then do guruhu laguhu nirnayah. We have to take the shlokam as it is and do it. अस्तु. Okay. Same slok ekam another anyam prashnam asti chet जीवलोकेस्मिन् तत्र पूर्वरूप सन्धि You cannot say bhavati. जीवलोके अस्मिन्. No, not asmin, right? Okay, we have to take as it is only. Correct. Okay, धन्यवादः. एकम् उदाहरणम् अस्ति. रुद्रजपे अश्वेभ्योऽश्वपतिभ्यश्च वो नमः इति आगच्छति. तत्र वयम् अश्वेभ्यो अश्वपतिभ्यश्च वो नमः इति वक्तुं न अर्हामः. किमर्थम् इत्युक्ते छन्दसः किं भवति, उल्लङ्घनं भवति. अश्वेभ्योऽश्वपतिभ्यश्च वो नमः इत्येव वक्तव्यम्. यद्यपि तत्र यदा कदा सम्यक् न भासते तादृशमेव वक्तव्यम्. तद् उदाहरणानि तु अनेकानि सन्ति, परन्तु यत्र अवग्रहचिह्नम् आगच्छति तत्र अर्थस्य एव श्रद्धया देयम् अश्रद्धया देयम् इत्येव अस्ति, परन्तु वयं तत्र अश्रद्धया अदेयम् इति वक्तुम् उच्चारणसमये न वक्तुं शक्नुमः. यथा अर्थस्य विवरणं दद्मः तस्मिन् समये एव
श्रद्धया देयम् अश्रद्धया अदेयम् इति वयं वदामः। किमर्थम् इत्युक्ते उच्चारणसमये छन्दसः एव प्राधान्यं भवति। विष्णुसहस्रनामे अपि अधिकमस्ति तादृशम्। अस्तु, विरमः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। हरिः ओम्। गृहकार्यं धन्यवादः महोदय। अहं प्रेषयिष्यामि महोदय। धन्यवादः। एकं प्रश्नमस्ति। ओ, प्रश्नः That अस्ति। लोकाभिरामं श्लोकं slide. Can you please pull up? एकः क्षणः।